नमस्ते श्री गुरुभ्यो नमः। श्री दुर्गा सप्तशतीय कीलकम्। अस्य श्री कीलकमन्त्रस्य शिव ऋषिः अनुष्टुप् छन्दः श्री महासरस्वती देवता श्री जगदम्बा प्रीत्यर्थं सप्तशती पाठांग कीलक स्तोत्र जपे विनियोगः। ओम नमश्चिण्डिकायै। मार्कण्डेय उवाच विशुद्ध ज्ञान देहाय त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्ति निमित्ताय नमः सोमार्धधारिणे सर्वमेतद्विजानीयान् मन्त्राणामभिकीलकं सोऽपि क्षेममवाप्नोति सततं जाप्य तत्परः। सिद्ध्यन्त्युच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतां देवीं स्तोत्रवृन्देन भक्तितः। न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्ध्येत सर्वमुच्चाटनादिकं। समग्राण्यपि सिद्ध्यन्ति लोकशङ्कामिमां हरः कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभं। स्तोत्रं वै चण्डिकायास्तु तच्च गुप्तं चकारसः समाप्नोति सुपुण्येन तां यथावन्नियन्त्रणां सोऽपि क्षेममवाप्नोति सर्वमेवं न संशयः। कृष्णायां वा चतुर्दश्याम् अष्टम्यां वा समाहितः तदाति प्रतिगृह्णाति नान्यैतेषा प्रसीदति। इत्थं रूपेण कीलेन महादेवेन कीलितं यो निष्किलां विधायैनां नित्यं जपति सुस्फुटं स सिद्धिः स गणः सोऽपि गन्धर्वो जायते नरः। न चैवाप्यटस्तस्य भयं क्वापि हि जायते नापमृत्युवशं याति मृत्यो मोक्षमवाप्नुयात्। ज्ञात्वा प्रारभ्य कुर्वीतः यकुर्वाणो विनश्यति ततो ज्ञात्वैव सम्पन्नमिदं प्रारभ्यते बुधैः। सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभं। शनैस्तु जाप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तत्। ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानिः परो मोक्षः स्तूयते सा न किं जनैः। इति श्रीभगवत्याः कीलकस्तोत्रं समाप्तम्। ಧನ್ಯವಾದಗಳು।